पुष्पाचनीहारश्च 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 वृत्रस्योष्मा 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 वैद्युतश्च नीहारः वैद्युतश्च नीहारः वैद्युतश्च नीहारः वैद्युतश्च नीहारः वैद्युतश्च नीहारः तौ तावेव प्रतिपद्येते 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 सेजगुंरात्री गर्भिणी पुत्रेण संवसति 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 तस्या वा एतदुर्बणम् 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 यद्रात्रौ रस्कुलः यद्रात्रौ रस्कुलः यद्रात्रौ रस्कुलः यद्रात्रौ रस्कुलः यद्रात्रौ रस्कुलः यथा गोर्गर्भिण्या उल्बणम् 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 एवमेतस्या उल्बणम् एवमेतस्या उल्बणम् एवमेतस्या उल्बणम् एवमेतस्या उल्बणम् एवमेतस्या उल्बणम् प्रदैष्टः प्रदजातपतिभिश्च भवति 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 य एवं वेद एतमुद्यन्तमपि यन्तं चेति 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 आरित्यः पुण्यस्य वत्सः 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 अथ पवित्राङ्गिरसः अथ पवित्राङ्गिरसः अथ पवित्राङ्गिरसः अथ पवित्राङ्गिरसः अथ पवित्राङ्गिरसः